गुङ्गुरुभ्यो नमः कुमारसूक्तम् ॐ अग्निर्होता नो अध्वरे वाजी सन् देवो देवेषु यज्ञ परित्रिविष्ट्यध्वरं यात्यग्निरधीरिव आ देवेषु प्रयो दधत् परिवाचपदि कविरग्निर्हव्यान्यक्रमे दधद्रत्नानि दाशुषे अयं य सृञ्जये पुरो दैववादे समिध्यदेद्युमा मित्रद्दम्भना खा वीर ईवतोऽग्नेरीशीदमर्त्य तिक्मजम्भस्य मील्हुष तमर्वन्दं न सानसिमरुषं न दिवशिशुं मर्मृज्यन्दे दिवे दिवे बोध यद्मा हरिभ्यां कुमार साह देव्य अच्छानहूद उदरम् उदत्या यजता हरीकुमाराल्साहदेव्यात्प्रयता सद्य आददे एष वां देवावश्विना कुमार साहदेव्या दीर्घायुरस्तु सोमक तं युवं देवावश्विना कुमारं साहदेव्यं दीर्घायुषं कृणोतन कुमारं माता युवति समुद्दं गुहा बिभर्दि न पित्रे अनीकमस्य न पुर पश्यन्ति निहितमरतो कमेतं त्वं युवते कुमारं पेशी बिभर्षि महिषी जजान पूर्वीर्हि गर्भशरदो ववर्धा पश्यं जातं यदसूदमाता हिरण्यदन्दं शुचिवर्णमारात्क्षेत्रादपश्यमायुधामिमानं ददानो अस्मा अमृतं विबुर्कृत् किं मामनिन्द्रा कृणवन्ननुग्धा क्षेत्रादपश्यं सनुदश्चरन्दं सुमध्युधं न पुरुशोभमानं न ता अगुर्भ्रन्नजनिष्ठहिषा पलिह्निरिद्युवतयो भवन्ती के मे मर्यगं वि गोभिर्न येषां गोपा अरणश्चिदास य ईं जगुर्भुरवते सृजन्द्वाजादि पश्व उपनश्चिकित्वान् वसां राजानं वसतिं जनानामरातयोनि ददुर्मर्त्येषु ब्रह्माण्यत्रेरव तं सृजन्तु निन्दिदारो निन्द्यासो भवन्तु शुनच्छिच्छेबं निदिदम् सहस्राद्युपादमुञ्जो अशमिष्टहीष एवासदग्नेवि मुमुग्धि पाशान्होदश्चिकित्व इह तु निषद्य प्रणीयमानो अप हि प्र मे देवानां व्रतपा उवाच इन्द्रो विद्वा अनुहित्वा तेनाहमग्ने अनुशिष्ट आगाम् वि ज्योतिषा बृहता भक्त्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्माया सहते दुरेवा शिशीते शृङ्गे रक्षसे विनिक्षे, उदस्वानासो दिवि युधा, रक्षसे हन्दवा उ मदे प्र रुजन्ति भामा न वरन्दे परिबोधो अदेवी एदं ते स्तोमं तुविजाद विप्रो रथं न धीर स्वपा अदक्षं यदीदघ्ने प्रदित्वं देव हर्या सर्वदीरभ एना जयेम तु विग्रीवो वृषभो वावृधानो शत्वर्य समजादिवेद इदीमग्निममृदा अवोजन् बर्हिष्मदे मनवे शर्म यं सद्धविष्मते मनवे शर्म यंसत्